हरिः ओम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। मातः समस्त जगताम् मधुकैटभारेः पक्षा विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजन प्रियदानशीले श्रीवेङ्कटेश जगिते तव सुप्रभातम्। मातः समस्त जगताम् मधुकैटभारेः पक्षा विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजन प्रियदानशीले श्रीवेङ्कटेश जगिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले इति शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ जगिते दयानिधे। अत्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदायपादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुह नारिकेलपूकद्रुमादिषु मनोहर पालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तम पञ्चरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्ता सलीलमथकेलिशुकाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्रे प्रकर्षमधुरस्वनजा विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भागा समग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम्। पृन्दावली च मकरन्धरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदध्रिमिमच्छमाने घोषालयेषु दधिमन्थन तीव्रघोषाः रोषात्कलिम् विदधते गगुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतानि वर्गाः हर्तुम् श्रियम् कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्री श्रीनिवास जगदेक दयैक सिन्धो श्रीदेवतागृह भुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्री श्रीनिवास जगदेक दयैक सिन्धो श्रीदेवतागृह भुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिका प्रव निर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्च सनन्तनाद्याः द्वारे वसन्ति वरवेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशैलगरुडाचल वेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्याम् त्वनीयवदतेरनिशम् वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृतानुधर्म रक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलि प्रविलसन् निज शीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। घाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हजाधिराजाः स्वस्वाधिकार महिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्परिकाव्यसौरिस्वर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निदान्तरङ्गाः कल्पागमाकलनया पुलताम् लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीम् परमाम् श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयाधिगुणामृताब्धे देवाधिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुड्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोल नृसिंहवर्णिन् स्वामिन् परस्वत तपोधन रामचन्द्र शेषांश रामयतु नन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलारवङ्गघनसार सुगन्धतीर्थम् दिव्यम् वियत्सरिति हेम घटेषु पूर्णम् धृत्वाद्य वैदिक शिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्तानुदेति विगतानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवास्ततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्तव योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैकसेतो वेदान्त वेद्य वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैकसेतो वेदान्त वेद्य वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थम् वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनम् पठितुम् प्रवृत्ताः तेषाम् प्रभातसमये स्मृतिरङ्गभाजाम् प्रज्ञाम् परार्थसुलभाम् परमाम् प्रसूते कमलाकुचोजुगकुङ्कुमतो निजतारुणितातुलनीलतनो। कमलायतलोचनलोकपते विजयी भव वेङ्कटशीलपते। कमलाकुचूचुक कुङ्कुमतो निजतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशीलपते। सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागत वत्सलसारनिधे परिपालय मामृतशैलपते। अतिवेलतया तव दुर्विषहैरनुवेल कृतैरपराधशतैः भरितम् भरितम् वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमते जनताभिमताधिगदानरतात् परदेवतया गदितान् निगमैः कमलादजितान्न परङ्गलजे। करवेणुरवावशगोपवधूशतकोटिवृतात्मरकोटिसमात् प्रतिवल्लभिकाभिमतात् सुखदात् वसुदेव सुतान्न परङ्गलजे। अभिराम गुणाकर दासरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दयाजलधे। अवनीतनया कमनीय करन्द जनीकर चारु मुखाम्बुरुहम् रजनीधर राजतमो विहरम् महनीयमहम् रघुराममये। सुमुखम् सुहृदम् सुलभम् सुखदम् स्वनुजम् च सुखादभमोगदम् अपहाय रघुद्महमन्यमहम् न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशम् ननाथो ननाथः सदा वेङ्कटेशम् स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियम् वेङ्कटेश प्रयच्छ प्रयच्छ। विना वेङ्कटेशम् ननाथो ननाथः सदा वेङ्कटेशम् स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियम् वेङ्कटेश प्रयच्छ प्रयच्छ। अहम् दूरतस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवाम् करोमि। सकृत्सेवया नित्यसेवा फलम् त्वम् प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्वम् शैलशिखामणे। ईशानाम् जगतोऽस्य वेङ्कटपते विष्णोः पराम् प्रेयसीम् तद्वक्षस्थल नित्यवासरसिकाम् रक्षाम् संवर्धिनीम् पद्मालङ्कृत पाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम्। ईशानाम् जगतोऽस्य वेङ्कटपते विष्णोः पराम् प्रेयसीम् तद्वक्षस्थल नित्यवासरसिकाम् दक्षान्ति संवर्धिनीम् पद्मालङ्कृत पाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तरतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्री वेङ्कटेश चरणौ शरणम् प्रपद्ये। आनूपुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभगतौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश चरणौ शरणम् प्रपद्ये। नद्यो विकासित मुदित्परसान्द्रराग सौरभ्य निर्भर सरोरुग साम्यवार्ताम् सम्यक् पदेषु विलेखयन्तौ श्रीवेङ्कटेश चरणौ शरणम् प्रपद्ये। रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरुह कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश चरणौ शरणम् प्रपद्ये। ताम्रोदरद्विधिपराजित पद्मरागौ बाह्यैर्महोभिरविभूतमहेन्द्रनीलौ उद्यन्नकांसुविरुदस्तशशाङ्गपादौ श्रीवेङ्कटेश चरणौ शरणम् प्रपद्ये। सप्रेमभीतिकमलाकर पल्लवाभ्याम् संवाहनेऽपि सपदिक्रममाददानौ। कान्ताववाङ्मनसगोचर सौकुमार्यौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। लक्ष्मी महीधरनुरूपनिजानुभावनीलादिदिव्यमहिषीकर पल्लवानाम् आरुण्य सङ्गमनतः किल सान्द्ररागौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। नित्यानमद्विदिशिवादि किरीटकोटि प्रत्युक्तदीप्तनवरत्नमः प्रलोहैः नीराजना विधिमुदारमुपाददानौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। विष्णोः पदे परमजिद्युदित प्रशंसौ यौ मध्व उत्सजिति भोग्यदयाभ्युपात्तौ भूयत्तदेतिरवपाणितलप्रतिष्ठौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति। भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। मन्मूर्ध्निकानि जपणे विकटाटवीडु श्री वेङ्कटाद्रिशिखरे शिरसि स्नुतीनाम् चित्तेऽप्यनन्यमनसाम् समवाहितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। अम्लानरिष्टतवनीतलकीर्णपुष्पौ श्री वेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनता प्रथमावगाह्यौ मातुस्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्पर तुला मधुरान्तरौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्य पदाम्बुजेन संसारतारकतयार्द्रदृगञ्जलेन सौम्योपयन्तृमुनिनाममदर्शितौ ते श्री वेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकजा त्वदुभाय भावे प्राप्त्ये त्वयि स्वयमुपेज दया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यम् स्याङ्किङ्करो गिरीश न जातु मह्यम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्री वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्री वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रम चक्षुषे चक्षुषे सद्वलोकानाम् वेङ्कटेशाय मङ्गलम् श्री वेङ्कटाद्रिशृङ्गाङ्ग्रमङ्गलाभरणाङ्घ्रये मङ्गलानाम् निवासाय श्रीनिवासाय मङ्गलम् सर्वावयव सौन्दर्य सम्पदा सर्वचेतसाम् तदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवद्याय सत्यानन्द चिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वदेहिने सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकालतत्त्वमष्टान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम् राजस्वचरणौ पुंसाम् शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिन्दते विश्वम् वेङ्कटेशाय मङ्गलम् स्रग्भूटाम्बरहेतीनाम् सुतमावामूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः। सर्वैश्च पूर्वैराचार्यैः सत्कृताजास्तु मङ्गलम्।